ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಯಾರು ಗುರುಪಾದಗಳನ್ನು ನಂಬಿ ಗುರುಪಾದಗಳನ್ನು ಆರಾಧಿಸಿ ಬದುಕುತ್ತಾರೋ ಅವರಿಗೆ ದೇವರ ಆಶೀರ್ವಾದ ದೊರೆಯುತ್ತದೆ ಈ ಗುರುವಾರ ನಾವು ಶ್ರೀ ಗುರುಪಾದ ಮಂತ್ರದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವ ಎರಡು ಸಾಲಿನ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿದರೆ ಇಷ್ಟಪಟ್ಟ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ ಜೀವನದ ಎಲ್ಲ ರೀತಿಯ ತೊಂದರೆ ದೂರವಾಗುತ್ತದೆ ಕಷ್ಟಗಳು ಹಾಗೂ ತಾಪತ್ರಯಗಳು ದೂರವಾಗುತ್ತವೆ ಮತ್ತು ಜೀವನದಲ್ಲಿ ಅಭಿವೃದ್ಧಿ ಕಾಣಿಸುತ್ತದೆ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿ ಗುರುವಾರ ಗುರುಗಳ ಪಾದಗಳನ್ನು ನೆನಪಿಸಿಕೊಂಡು ಕೇಳಿದರೆ ಉತ್ತಮ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಶ್ರೀ ಅರ್ಜುನರಿಗೆ ಒಂದು ಬುದ್ಧಿ ಮಾತನ್ನು ಹೇಳುತ್ತಿದ್ದಾರೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ ದೇಹಿನೋಸ್ಥಾ ದೇಹೇ ಕೌಮಾರಂ ಯೌವನಂ ಜರ ದೇಹಾಂತಕ ಪ್ರಾಪ್ತಿ ಧೀರಸ್ತತ್ರ ಮುಹಿಯತಿ ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ದೇಹಿಗಳಿಗೆ ಅಂದರೆ ಮನುಷ್ಯರಿಗೆ ಈ ದೇಹದಲ್ಲಿ ಬಾಲ್ಯ ಯೌವನ ವೃದ್ಧಾಪ್ಯಗಳಾಗುವಂತೆ ಬೇರೆ ದೇಹ ಪ್ರಾಪ್ತಿಯೂ ಆಗುವುದು ಧೀರನು ಅಂದರೆ ಜ್ಞಾನಿಯು ಈ ವಿಷಯದಲ್ಲಿ ಮೋಹಿತನಾಗುವುದಿಲ್ಲ ಎಂದು ಭಕ್ತರೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಬಟನನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ರಕ್ಷಿಸಿ ಗುರುಗಳೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे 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 गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे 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 गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे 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 गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं निटलान्तरालविहारिणम् प्रातरेव हि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे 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 गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं निटलान्तरालविहारिणम् प्रातरेव हि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं <स्रावागैद> निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं निटलान्तराल विहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे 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 गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरं निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् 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 निटलान्तरालविहारिणम् प्रातरेव हि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेव हिमानसे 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 गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् <tries> निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहि मानसे गुरुपादुकाद्वयमाश्रये सर्वकारणमीश्वरम् निटलान्तरालविहारिणम् प्रातरेवहिमानसे गुरुपादुकाद्वयमाश्रये